भूमि सन्तुष्टो भव जस्याति क्रियते होम तस्मै सन्धि प्रयच्छत चतुर्वर्गपरं अस्माकं यजमानस्य विघ्नराजमणीश्वरं श्रीवादलाभिमूलानन्दे। କଣ କରିବ କି? हलायुधं नमस्तुभ्यं नमस्ते मुसलायुधं रेवती रमण राम कामपाल नमस्तुते। ओं नमो भगवते वासुदेवाय स्वाहा। इदं बलदेवाय ओं जगतानन्द कन्दाय प्रणतार्तिहराय च नीलाचल निवासाय जगन्नाथाय ते नमः। ओं क्लीं स्वाहा। इदं जगन्नाथाय जय भद्रा सुभद्रेतम सर्वेषां भद्रदायिने भद्रा भद्रस्वरूपी त्वं भद्रकाली नमोस्तुते। ओं ह्रीं स्वाहा। इदं सुभद्रादिव्ये सुदर्शन महाभाग हरिदक्षाकरे स्थिता सुरासुरा नमस्कृता कृतविद्या नमस्तुते। ओं सं स्वाहा। इदं सुदर्शन चक्राय उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युर्मृत्युं नमाम्यहं स्वाहा। इदं लघु नृसिंहाय ओं।